श्री अन्नपूर्णा अष्टोत्तरशतनामाणि ॐ अन्नपूर्णायै नमः ॐ शिवायै नमः ॐ देव्यै नमः ॐ भीमायै नमः ॐ पुष्ट्यै नमः ॐ सरस्वत्यै नमः ॐ सर्वज्ञायै नमः ॐ पार्वत्यै नमः ॐ दुर्गायै नमः ॐ शर्वाण्यै नमः ॐ शिववल्लभायै नमः ॐ वेदवेद्यायै नमः ॐ महाविद्यायै नमः ॐ विद्यादात्र्यै नमः ॐ विशारदायै नमः ॐ कुमार्यै नमः ॐ त्रिपुरायै नमः ॐ बालायै नमः ॐ लक्ष्यै नमः ॐ भयहारिण्यै नमः ॐ भवान्यै नमः ॐ विष्णुजनन्यै नमः ॐ ब्रह्मादिजनन्यै नमः ॐ गणेशजनन्यै नमः ॐ शक्त्यै नमः ॐ कुमारजनन्यै नमः ॐ शुभायै नमः ॐ भोगप्रदायै नमः ॐ भगवत्यै नमः ॐ भक्ताभीष्टप्रदायिन्यै नमः ॐ भवरोगहरायै नमः ॐ भव्यायै नमः ॐ शुभ्रायै नमः ॐ परममङ्गलायै नमः ॐ भवान्यै नमः ॐ चञ्चलायै नमः ॐ गौर्यै नमः ॐ चारुचन्द्रकलाधराय नमः ॐ विशालाक्ष्यै नमः ॐ विश्वमातायै नमः ॐ विश्ववन्ध्यायै नमः ॐ विलासिन्यै नमः ॐ आर्यायै नमः ॐ कल्याणनिलयायै नमः ॐ ॐद्राण्यै नमः ॐ कमलासनायै नमः ॐ शुभप्रदायै नमः ॐ शुभायै नमः ॐ अनन्तायै नमः ॐ मत्तपीनवयोधराय नमः ॐ अम्बायै नमः ॐ संहारमथन्यै नमः ॐ ॐडान्यै नमः ॐ सर्वमङ्गलायै नमः ॐ विष्णुसंसेवितायै नमः ॐ सिद्धायै नमः ॐ ब्रह्माण्यै नमः ॐ सुरसेवितायै नमः ॐ परमानन्ददायै नमः ॐ शान्त्यै नमः ॐ परमानन्दरूपिण्यै नमः ॐ परानन्दप्रदायै नमः ॐ परोपकारनिरतायै नमः ॐ परमायै नमः ॐ भक्तवत्सलायै नमः ॐ पूर्णचन्द्रनिभांशुकायै नमः ॐ शुभलक्षणसम्पन्नाय नमः ॐ शुभानन्दगुणार्णवायै नमः ॐ शुभायै नमः ॐ सौभाग्यनिलयायै नमः ॐ शुभदायै नमः ॐ रतिप्रियायै नमः ॐ चण्डिकायै नमः ॐ चण्डमदनायै नमः ॐ चण्डदर्पनिवारिण्यै नमः ॐ मार्ताण्डनयानायै नमः ॐ साध्व्यै नमः ॐ महास्वाध्यै नमः ॐ चन्द्राग्निनयनायै नमः ॐ सत्यै नमः ॐ पुण्डरीकहारायै नमः ॐ पूर्णायै नमः ॐ पुण्यदायै नमः ॐ पुण्यरूपिण्यै नमः ॐ मायातीतायै नमः ॐ श्रेष्ठधर्मात्मवन्दितायै नमः ॐ असृष्ट्यै नमः ॐ सङ्गरहितायै नमः ॐ वृषारूढायै नमः ॐ शूलहस्तायै नमः ॐ स्थितिसंहारकारिण्यै नमः ॐ मन्दस्मितायै नमः ॐ स्कन्दमातायै नमः ॐ शुद्धचित्तायै नमः ॐ मुनिस्तुतायै नमः ॐ महाभगवत्यै नमः ॐ दक्षायै नमः ॐ दक्षाध्वरविनाशिन्यै नमः ॐ सर्वार्थदात्यै नमः ॐ सावित्र्यै नमः ॐ सदाशिवकुटुम्बिन्यै नमः ॐ नित्यसुन्दरसर्वाङ्ग्यै नमः ॐ सच्चिदानन्दलक्षणायै नमः ॐ सर्वदेवतासम्पूज्यायै नमः ॐ शङ्करप्रियवल्लभायै नमः ॐ सर्वाधारायै नमः ॐ महासाध्व्यै नमः ॐ श्री अन्नपूर्णायै नमः श्री अन्नपूर्णा अष्टोत्तरशतनामावली